नमः पाणिनये। मित्राणि, भवतां सर्वेषां हार्दं स्वागतम्। अधुना वयम् अन्योन्याश्रयदोषविषये किञ्चित् जानीमः। पश्यतु, अन्योन्याश्रयदोषः कः, कदा एषः प्रसङ्गः समुदेति, कथं प्रश्नाः भवन्ति। पुनः एकः प्रश्नः भवितुमर्हति, यदि अष्टाध्याय्यां हलन्त्यम् इति सूत्रम् एकवारं पठितं तर्हि भट्टोजिदीक्षितमहोदयेन सिद्धान्तकौमुद्यां किमर्थं वारद्वयं पठितम्? अत्र कः लाभः अस्ति? किं वा प्रयोजनं? प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। अर्धमात्रलाघवेन पुत्रोत्सवः मन्यन्ते वैयाकरणः इति। तर्हि अत्र भट्टोजिदीक्षितमहोदयेन कथं वारद्वयं पठितं, किमर्थम् इति विचारः अत्र अपेक्षितः वर्तते। तर्हि पश्यतु, आदौ अस्माभिः ज्ञातव्यम्, एषः प्रसङ्गः किमर्थं? प्रत्याहारनिर्माणाय। प्रत्याहारनिर्माणाय पुनः इत्संज्ञाविधानाय एषः प्रसङ्गः आगच्छति। इदानीं चिन्तयतु, प्रथमं सूत्रमस्ति हलन्त्यम्। हलन्त्यम् इति सूत्रेण इत् संज्ञा भवति। कस्य इत् संज्ञा भवति? हलन्त्यम् इति यत् सूत्रमस्ति, एतत् सूत्रम् इत् संज्ञाविधानाय एव पठितं, परन्तु अनेन सूत्रेण कस्य इत् संज्ञा भवति? हल् प्रत्याहारस्थवर्णानाम् अथवा हलः। हलः इत् संज्ञा भवति कदा? यदि उपदेश अवस्थायां, नाम धातु मध्ये भवतु, सूत्रेषु भवतु, प्रत्यये भवतु, आगमे भवतु, यदि उपदेश अवस्थायां हल् वर्णः अन्ते अस्ति, तदा अनेन सूत्रेण, हलन्त्यमिति सूत्रेण इत् संज्ञा भवति। कस्य? हल् इति वर्णस्य। परन्तु हल् नाम किम् इति ज्ञानं कथं भविष्यति? यावत्पर्यन्तम् आदिरन्तेन सहेत इति सूत्रं न पठितम्, अनेन सूत्रेण प्रत्याहारः न कृतः, तर्हि हल् इत्यस्य ग्रहणं वयं कथं कर्तुं शक्नुमः? हल् नाम किम् इति प्रश्नः भवति खलु। यतोहि हल् इत्यस्य अर्थबोधः न भवति। तर्हि आदिरन्तेन सहेत इति सूत्रस्य आवश्यकता भवति। हल् प्रत्याहारनिमित्तं हल् इति पदार्थस्य ज्ञानाय, हल् नाम किम् इति प्रश्नस्य समाधानाय हल् प्रत्याहारः ज्ञातव्यः। तर्हि हल् प्रत्याहारः केन सूत्रेण निर्मीयते? प्रत्येकमपि प्रत्याहारः आदिरन्तेन सहेत इति सूत्रेण निर्मीयते। अस्तु, तर्हि आदौ वयं प्रत्याहारस्य निर्माणं कुर्मः, तदनन्तरं हलन्त्यमिति सूत्रस्य पठनं कुर्मः। तर्हि यदा प्रत्याहारनिर्माणाय वयं प्रयतामहे, तस्मिन् समये आदिरन्तेन सहेत इति सूत्रस्य कृते इत् वर्णस्य आवश्यकता अस्ति। सः इत् वर्णः अन्त्य इति वर्णः भवतु। अन्त्य इति वर्णेन सह आदिवर्णः मिलित्वा प्रत्याहारस्य निर्माणं भवति। तर्हि इति वर्णस्य आवश्यकता कस्य कृते अस्ति? आदिरन्तेन सहेत इति सूत्रस्य कृते प्रत्याहारनिर्माणाय इति संज्ञकः वर्णः आवश्यकः। तर्हि यदि हलन्त्यं सूत्रस्य पठनं न क्रियते आदौ, इति संज्ञापि न भवति। इदानीम् इति नास्ति चेत् आदिरन्तेन सहेत सूत्रेण प्रत्याहारस्य निर्माणं कथं भविष्यति? तर्हि प्रत्याहारनिर्माणाय आदिरन्तेन सहेत इति सूत्रस्य कृते इत् पदस्य आवश्यकता अस्ति। इत् केन सूत्रेण भवति? हलन्त्यं सूत्रेण।
हलन्त्यं सूत्रस्य सहायम् आवश्यकं भवति। इति पदार्थस्य बोधाय इति पदार्थस्य अवगमनाय हलन्त्यं सूत्रस्य आवश्यकता वर्तते। कस्य कृते? आदिरन्तेन सहेता इत्यस्य कृते। हलन्त्यं सूत्रस्य हल् पदार्थज्ञानाय, हल् नाम किम् इति पदार्थबोधाय आदिरन्तेन सहेता इति सूत्रस्य आवश्यकता वर्तते। पश्यतु, हलन्त्यं सूत्रस्य पार्श्वे किम् अस्ति? इत् अस्ति, हल् नास्ति। हल् नास्ति, इत् अस्ति। आदिरन्तेन सहेता इति सूत्रस्य पार्श्वे किम् अस्ति? हल् तु अस्ति, परन्तु हल् निमित्तं किम् आवश्यकम्? इत् आवश्यकम्। तर्हि इदानीम् आदिरन्तेन सहेता कृते यत् इत् पदम् आवश्यकम् एतद् नास्ति खलु, एतद् आवश्यकं वर्तते। हल् तु अस्ति प्रत्याहारनिर्माणे, हल् प्रत्याहारस्य क्षमता वर्तते आदिरन्तेन सहेता कृते, परन्तु कथं प्रत्याहारनिर्माणं भविष्यति? इत् पदेन सह। तर्हि इत् निमित्तम् आदिरन्तेन सहेता इति सूत्रं हलन्त्यम् इत्यस्य समीपं गच्छति। हलन्त्यम् इति सूत्रं हल् पदार्थज्ञानाय आदिरन्तेन सहेता इति सूत्रस्य समीपं गच्छति। तर्हि एतत् सूत्रद्वयं, हलन्त्यं पुनः आदिरन्तेन सहेता इति सूत्रद्वयं परस्परम् अन्योन्याश्रितं भवति। नाम प्रत्येकमपि सूत्रं स्वस्य घटकस्य ज्ञानाय अवबोधनाय च किं भवति? उभयोः एकवाक्यता आवश्यकी भवति, उभयोः सामञ्जस्यं वर्तते। तर्हि अन्योन्याश्रयाणि, अन्योन्याश्रितम्, अन्यः अन्याश्रितः भवति वा अन्याश्रयः। इदानीम् अन्याश्रयः अन्यः भवति। हलन्त्यम् इति सूत्रम् आदिरन्तेन सहेता इति सूत्रस्य उपरि आश्रितः भवति। आदिरन्तेन इति सूत्रम्, आदिरन्तेन सहेता इति सूत्रम् इति पदार्थज्ञानाय हलन्त्यम् इति सूत्रस्य उपरि आश्रितः भवति। तर्हि परस्परम् अन्योन्याश्रितं। तर्हि अन्योन्याश्रयाणि कार्याणि न प्रकल्प्यन्ते इति नियमेन यदि अन्योन्याश्रयाणि कार्याणि सन्ति तर्हि एतेषां प्रकल्पनं न भवति। अतः एषः एकः दोषः भवति। तर्हि अन्योन्याश्रयदोषस्य निवारणाय कयटादिभिः अपि तत्र भाष्यादिषु वर्णनं कृतं वर्तते। अत्र भट्टोजिदीक्षितमहोदयेन एकः उपायः प्रकल्पितः अस्ति। तर्हि कः उपायः? हलन्त्यमिति सूत्रं पुनः एकवारं पठितम्, वारद्वयं। तर्हि प्रथमहलन्त्यमिति सूत्रेण, प्रथम यत् अस्ति हलन्त्यं सूत्रेण हल् प्रत्याहारस्य ग्रहणं न क्रियते। 14 माहेश्वरसूत्रेषु 14तमं यत् सूत्रमस्ति, अन्तिमसूत्रं किमस्ति? अन्तिमसूत्रं हल् इति सूत्रम्। हल् सूत्रे अन्त्यम् इति स्यात् इति उच्यते। माहेश्वरसूत्रेषु यत् अन्तिमं सूत्रमस्ति हल् सूत्रं, तस्मिन् सूत्रे अन्त्यवर्णः इत्संज्ञकः भवति। तर्हि इदानीम् अन्त्यवर्णः कः? ल। एतत् अहं प्रथमहलन्त्यं सूत्रस्य कृते वदामि। तर्हि प्रथमहलन्त्यं सूत्रेण हल् सूत्रस्य यः लकारः अस्ति, अन्तिमलकारः, तस्य एव इत्संज्ञा भवति। तर्हि इदानीम् इत्संज्ञा जाता कस्य? हल् सूत्रस्य लकारस्य, अन्तिमवर्णस्य। इदानीं हल् सूत्रे यः ल अस्ति सः लकारः इत्संज्ञकः अस्ति। इत्संज्ञकः वर्णः कस्य कृते आवश्यकः? आदिरन्तेन सहेता इति सूत्रस्य कृते आवश्यकः। तर्हि प्रथमहलन्त्यं सूत्रेण हल् सूत्रस्य लकारस्य इत्संज्ञां कृत्वा तदनन्तरम् आदिरन्तेन सहेता इति सूत्रं पठ्यते। तर्हि आदिरन्तेन सहेता इदानीं लकारं पश्यति। आदिवर्णः ह इति, हयवरट् इत्यस्य हकारः आदिवर्णत्वेन गृह्यते। हल् सूत्रस्य लकारः सः इत्संज्ञकः अस्ति, प्रत्याहारनिमित्तं
इत्संज्ञकः वर्णः आवश्यकः इदानीं तु अस्ति, तो लड़की मिल गई, इदानीं एषः अपि इदानीं सिद्धः, तर्हि उभयोः इदानीं मेलनं भवति। तर्हि हकारस्य लकारेण सह मेलनं कृत्वा प्रत्याहारस्य निर्माणं भवति। हयवरट् इत्यस्य ह, हल् इत्यस्य ल। तर्हि यदा हल् प्रत्याहारः निर्मितः, इदानीं हल् प्रत्याहारे सर्वेपि व्यञ्जनवर्णः आगतः, हल् प्रत्याहारस्थवर्णः आगतः, हल् प्रत्याहारः इदानीं सिद्धः। इदानीं हल् प्रत्याहारः कस्य कृते आवश्यकः? हलन्त्यं सूत्रस्य कृते। इदानीं पुनः भट्टोजीदीक्षितमहोदयेन हलन्त्यं सूत्रं पुनः पठ्यते। इदानीम् अस्य सूत्रस्य कः अर्थः? उपदेशे अन्त्यं हल् इति स्यात्। उपदेशे अन्त्यं हल् नाम उपदेश अवस्थायां यः अन्तिम हल् प्रत्याहारस्थवर्णः अस्ति, हल् प्रत्याहारस्थ नाम व्यञ्जनवर्णः अस्ति, सः इत्संज्ञकः भवति। अनेन किं जातं? प्रथम हलन्त्यं सूत्रस्य इत्संज्ञा या विहिता, प्रथम हलन्त्यं सूत्रस्य उपरि आदिरन्तेन सहेता इति सूत्रम् आश्रितः अस्ति। हलन्त्यम् इति अस्ति, पश्यतु, प्रथम हलन्त्यं, तदनन्तरम् आदिरन्तेन सहेता, तदनन्तरं पुनः हलन्त्यं। तर्हि प्रथम हलन्त्यं सूत्रस्य उपरि आश्रितः कः? आश्रितमस्ति आदिरन्तेन सहेता। परन्तु आदिरन्तेन सहेता इति सूत्रस्य उपरि आश्रितं नास्ति प्रथम हलन्त्यं सूत्रं, यतोहि तस्य कृते हल् प्रत्याहारः नावश्यकः, केवलं हल् सूत्रम् आवश्यकमासीत्। चतुर्दशमाहेश्वरसूत्रे तद् अस्ति एव रेडिमेड्। इदानीम् आदिरन्तेन सहेता इति सूत्रस्य उपरि आश्रितं किम् अस्ति? हलन्त्यं। तर्हि प्रथम हलन्त्यम् आदिरन्तेन सहेता इति सूत्रस्य उपरि आश्रितं नास्ति, आदिरन्तेन सहेता इति सूत्रं प्रथम हलन्त्यम् इति अस्य उपरि आश्रितं वर्तते। द्वितीयं यत् हलन्त्यं सूत्रमस्ति तत् आदिरन्तेन सहेता उपरि आश्रितम् अस्ति। तर्हि परस्परं यत् अन्योन्याश्रितम् आसीत् तदिदानीं दूरम् अभूत्, दूरी अभवत्। अन्योन्याश्रयदोषः इदानीं निवारितः। तर्हि अनेन वारद्वयं हलन्त्यं सूत्रस्य पठनेन अन्योन्याश्रयदोषस्य निवारणं क्रियते भगवता भट्टोजीदीक्षितमहोदयेन। तर्हि एवम् अन्योन्याश्रयदोषः विचार्यते। अत्र बहुत्र इंटर्व्यू मध्ये साक्षात्कारेषु प्रश्नाः सम्भवन्ति, अतः अस्मिन् विषये अस्माकं स्पष्टता आवश्यकी। एकः अन्यस्य उपरि आश्रितः भवति, परन्तु उभौ यदि परस्परम् आश्रितौ भवतः तर्हि तत्र अन्योन्याश्रयाणि कार्याणि न प्रकल्प्यन्ते। अतः तं दोषं दूरीकर्तुम् अयं प्रयासः भट्टोजीदीक्षितमहोदयेन स्वग्रन्थे सिद्धान्तकौमुद्यां विहितः अस्ति। तर्हि अहं चिन्तयामि येषां शङ्काः आसन् अस्मिन् विषये यदि स्पष्टता न आसीत् तर्हि भवतां कृते अयं विचारः स्पष्टतायै कल्पेत। अतः भवतां सर्वेषां कृते शुभकामनाः वितीर्य प्रणमान् च प्रत्यर्प्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।